श्रीविद्यां परिपूर्णमेरुशिखरे बिन्दुत्रिकोणे स्थितां वागीशादि समस्तभूतजननीं मञ्चे शिवाकारके श्री समस्तभूतजननीं मञ्चे श्रीब्रह्मा विद्यां भजे श्रीब्रह्मा विद्यां भजे पञ्चपूजा कृत्वा योनिमुद्रां प्रदर्स्व ककाराः पातु शिशं मे

संगी का का मे सकार हस्कंध काकारो हृदय पातु हकारो झट रथ अकारो नाभिदेश शम मम सकार पा चोरमी ककार पाँ जानु सकार पा तो चोरमी ककार पा तो लकारः पातु झङ्घे मे ह्रीङ्कारः पातु गुल्भकौ शक्तिकूटं साधा पातु पाधौ रक्षतु सर्वदा शक्तिकूटं साधा पातु पादौ रक्षतु सर्वदा कृतं चैतत्कवचं यो जपि नरः प्रत्यहं नियतः प्रातस्तस्य लोका वशं वदाः प्रत्यंहं नियतः प्रातस्तस्य लोका वशं वदाः लोकावशम वदा